ॐ ओंकारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं षष्ठस्कन्ध चतुर्थाध्यायः। दक्षों के द्वारा भगवान को स्तुति ओ भगवान का आविर्भाव। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं तथा च मुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। राजोवाच देवासुरनृणां सर्गो नागानां मृगपक्षिणां सामासिकस्त्वया प्रोक्तो जस्तु स्वयंभुवेन्तरे। तस्यैव व्यासमिच्छामि ज्ञातुं ते भगवन् यथा अनुसर्गं जया शक्त्या ससर्ज भगवान् परः। सुत उवाच इति सम्प्रश्नमाकर्ण्य राजर्षे बादरायणि प्रतिनन्द्य महायोगी जगाद मुनिसत्तमः। श्रीशुक उवाच यदा प्रचेतसपुत्रा दश प्राचीनवर्ष अन्तः समुद्रादुन्मुन्ना ददृशुर्गां द्रुमैर्वृताम्। द्रुमेभ्यः क्रुध्यमानास्ते तपोदीपितमन्यवः मुखतो वायुमग्निं च शुश्रूजुस्तद्विधक्षया। ताभ्यां निर्जह्यमानां स्तान् उपलभ्य कुरुद्वः। राजोवाच महान् सोमो मन्युं प्रशमन्यव। माद्रुमेभ्यो महाभागा दीनेभ्यो द्रग्धुमर्हत विवर्धीयैष्यशवो यूयं प्रजानां पतयः कृता। ओहो प्रजापतिपतिर्भगवान् हरिरव्यय वनस्पतिनुषोधिश्च ससर्जोर्जिमिषं प्रभु। अन्नं चराणामचरां यपदः पादचारिणम् अहस्त्या हस्तयुक्तानां द्विपदां च चतुष्पदः। जूयं च पित्रान्वादिष्टा देवदेवेन चानुगः
प्रजासर्गाय हि कथं वृक्षान् निर्दग्धुमनर्थ आतिष्ठत सतां मार्गं कोपं गच्छत दीपितं पित्रा पितामहेनापि दृष्टं वः प्रपितामहै तोकानां पितरौ बन्धु दृशः पक्ष्मो स्त्रियः पतिः प्रजानां भिक्षूणां गुह्यज्ञानां बुधसुहृत् अन्तर्देहेषु भूतानाम् आत्मस्ते हरिरीश्वर सर्वं तद्धिष्ण्यमीक्षद्वैवमेवं वसो वस्तुशीतो यसौ अन्तर्देहेषु भूतानाम् आत्मस्ते हरिरीश्वर सर्वं तद्धिष्ण्यम् इक्षद्वमेवं वस्तुशीते यसौ जः समुत्पतितं देह आकाशान् मन्यमुल्बणम् आत्मजिज्ञासया यच्चेत् स गुणानतिवर्तते अलं दग्धैर्ध्रुवैर्दानैः खिलानां शिवमस्तु वः बिबार्खि एषा वराकन्या पत्नीत्वे प्रतिगृह्यताम् इत्यामन्त्र्य वरारोहां कन्यामप्सरसीं नृपं सोमो राजा ददौ दत्त्वा ते धर्मेणोमुपजेमिरे तेभिः अस्तस्यां समभवदक्ष प्राचेतस किल यस्य प्रजा विसर्गेण लोका पूरितास्त्रयः यथा ससर्ज भूतानि दक्षो दुहितृवत्सल रेतसा मनसा चैव तन्मावहितः शृणुः मनसैव सृजत्पूर्वं प्रजापतिमः प्रजा देवासुर मनुष्यादीन् नवः स्थलजलौकस तमो भृङ्गित्यमालोक्य प्रजासर्गं प्रजापतिः विन्ध्यपादानुपवृज्य सोऽचरत् दुष्करं तपः तत्राघमर्षणं नाम तीर्थं पापहरं परम् उपसृष्ट्यानुशवनं तपसातो सयद्धरिम् अस्तौ सिद्धं स गुह्येन भगवन्तं मधुक्षजं तुभ्यं तदभिधास्यामि कस्यातुष्यत् जतो हरिः प्रजापतिरुवाच नमः पराय वितथानुभूतये गुणत्रयाभासनिमित्तबन्धवे अदृष्टधाम्ने गुणतत्त्वबुद्धिभिः निवृत्तमानाय दधे स्वयं भवेत् न दस्य सख्यं पुरुषो वैति सख्यो सखा वसं संवत्सतः पुरेऽस्मिन् गुणो यथा गुणिनो व्यक्तदृष्टे तस्मै महेशाय नमस्करोमि देहो सवोक्षामनवो भूतमात्रा नात्मानं च विदुः परं यत् सर्वं पुमान् वेद गुणांश्च तज्ञो न वेद सर्वज्ञमनन्तमीडे यदोपरामो मनसो नाम रूपस्य दृष्ट श्रुति सम्प्रमुक्षत् जयते केवलया स्वसंस्थया हंसाय तस्मै शुचिसद्मने नमः मनीषिणोऽन्तरहृदि सन्निवेशितं स्वशक्तिभिर्नव भविष्यत्रिवृद्भिः वह्निं यथा दारुणि पाञ्चदश्यं मनीषया निष्क्रसन्ति गूढम् स वै ममाशेषविशेषमाया निषेधनिर्वाणसुखानुभूति स सर्वनाम शतविश्वरूप प्रसीदतां मुनिरुक्तात्मशक्तिः यज्जन्निरुक्तं वचसा निरूपितं ध्याख्यभिर्वा मनसा भूतजस्य मा भूत्स्वरूपं गुणरूपं हि तत्तत् स वै गुणापाय विसर्गलक्षण यस्मिन् जतो येन च यस्य तस्मै जज्जो यथा कुरुते कार्यते च परावरेषां परं प्राक्ष्य प्रसिद्धं तद्ब्रह्म तद्धे तुरनोऽन्यदेकम् यत्शक्तयो वदतां वादिनां वै विवादसंवादभुवो भवन्ति कुर्वन्ति चैषां मुहुरात्ममोहं तस्मै नमो अनन्तगुणाय भुम्ने
अस्तीति नास्तीति च वस्तुनिष्ठयो रेकस्तयोर्भिन्न विरुद्धधर्मयो अवेक्षितं किञ्चन योगसाङ्ख्ययोः समं परं ह्यनुकूलं वर्तते जो अनुग्रहार्थं भजतां पादमूलम् अनामरूपो भगवानन्तः नामानि रूपाणि च जन्मकर्मभिः भेजे समह्यं परमः प्रसीदतु यः प्राकृतेर्ज्ञानपथैर्जनानां यथा स्वयं देहगतो विभाति यथा नीलः पार्थवमाश्रितो गुणं स ईश्वरो मे कुरुतान् मनोरथम्। श्रीशुक उवाच इति स्तुतः संस्तुवतः स तस्मिन्नघमर्षणे आविरासीत् कुरुश्रेष्ठ भगवान् भक्तवत्सलः कृतः पादसुपर्णांसे प्रलम्बाष्ट महाभुज चक्रशङ्खासि चर्मेषु धनुः पाश गदाधरः पीतवासा घनश्याम प्रसन्नवदनेक्षण वनमाला निवीताङ्गो रसश्रीवत्सुकौस्तुभः महाकिरीटकटक स्फुरन्मकरकुण्डल काञ्चुङ्गल्यवलयन् नुपुराङ्गदभूषितः त्रैलोक्यमोहनं रूपं बिभ्रत्रिभुवनेश्वर ब्रूतो नारदनन्दाद्यैः पार्षदैः सुरयूथपैः स्तूयमानो अनुगायद्भिः सिद्धगन्धर्वचारणैः रूपं तन्महदाश्चर्यं विचक्ष्यागतसाध्वस न नाम दण्डवत् भूमौ प्रवृष्टात्मा प्रजापतिः न किञ्चित् नो दरीयतु वसकत् तीव्रया मुदा आपुरीत मनोद्वारैर्हर्दिन्यैव निर्झरैः तं तथा वनतं भक्तं प्रजाकामं प्रजापतिं चित्तज्ञ सर्वभूतानाम् इदमाह जनार्दनः। श्रीभगवानुवाच प्राचेतस महाभाग संसिद्धस्तपसा भवान् यश्रद्धया मत्परया मयि भावं परं गतः प्रीतोऽहं ते प्रजानाथ यत्तेष्योद्ग्रहणं तप ममैष कामभूतानां यद्भूयासुर्विभूतयः ब्रह्मा भवतं च मनवो विबुधेश्वरा विभूतयो मम हेतो भूतानां भूतिहेतवः तपो मे हृदयं ब्रह्मं स्तनुर्विद्या क्रियात्कृतिः अङ्गानि क्रतवो जाता धर्मात्मा सबः अहमेवासमवेग्रे अहमेवासमेवाग्रे नान्यत् किञ्चातरं बहि संज्ञानमात्रम् अव्यक्तं प्रसुप्तम् इव विश्वतः अहमेवासमेवाग्रे नान्यत् किञ्चान्तरं बहि संज्ञानमात्रम् अव्यक्तं प्रसुप्तम् इव विश्वतः मयानन्त गुणेनन्ते गुणतो गुणविग्रह यदासीत् तत एवाद्य स्वयंभू समभूदजः स वै यदा महादेवो मम वीर्योपगृह्णीत मेने खिलमिवात्मानं मुद्यत सर्गकर्मणि अथ मे अभिहितो देव तपोतप्यतदारुणं नव विश्वसृजोजुष्मान् जेना तव सृजद्विभुः एषा पञ्चजनस्याङ्गदुहिता वै प्रजापते अशक्नी नाम पत्नीत्वे प्रजेश प्रतिगृह्यताम् मिथुन व्यवाया धर्मस्थं प्रजासर्गम् इमं पुनः मिथुन व्यवाय धर्मिण्यां भूरिशो भावयिष्यसि तत्तोधस्तात् प्रजाः सर्वा मिथुनी भूयमायया मदीयया भविष्यन्ति हरिष्यन्ति च मे बलिम्। श्रीशुक उवाच इत्युक्त्वा मिषतस्तस्य भगवान् विश्वभावन स्वप्नोपलब्धार्थ इव
तत्रैवान्तर्दधे हरिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चतुर्थोऽध्यायः। भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।